विश्वक्सेन महाबाहो शङ्खचक्रगदाधर मुकुन्दद्वारनिलयं विश्वक्सेन महामाश्रये। विश्वक्सेन महागणपते नमः। पूजमानसो ध्यायामि समर्पयामि आवाहयामि रत्नसिंहासनं समर्पयामि पादयोः पाद्यं पाद्यं समर्पयामि हस्तयोः अर्घ्यमर्घ्यं समर्पयामि मुखे आचमनीयमाचमनं समर्पयामि तपयामि स्नानं भूतोण्डु नीरलदि आपोरिष्टामजोपवत्सानमूर्तेन महेरणाय दक्षसे उषदेर्वादरः तस्मारङ्गमां वायुशिक्षाय आपो जनकधातुः महागणपतये नमः। स्नानं समर्पयामि स्नानाङ्ग आचमनं समर्पयामि गणपतये नमः। वस्त्रार्थम् उपवेतार्थम् आभरणार्थं पुष्पाणि समर्पयामि महागणपतये नमः। अलङ्करणार्थे हरिद्राचूर्णं समर्पयामि कुङ्कुमचूर्णं समर्पयामि मङ्गलद्रव्याणि समर्पयामि यो वां पुष्पं वेद पुष्पवान् प्रजावान् पुष्पवान् भवति चन्द्रमावां पुष्पं पुष्पवान् प्रजावान् पुष्पवान् भवति पुष्पमालिकां समर्पयामि अथ पुष्पै पूजयामि। ಅಲ್ಲಿಂದನೇ ಗಣಪತಿ ಪೂಜೆ ಮಾಡ್ತಾರೆ। ಸುಮುಖಾಯ ನಮಃ ಏಕದಂತಾಯ ನಮಃ ಕಪಿಲಾಯ ನಮಃ ಗಜಕರ್ಣಿಕಾಯ ನಮಃ ಲಂಬೋದರಾಯ ನಮಃ ವಿಕಟಾಯ ನಮಃ ವಿಘ್ನರಾಜಾಯ ನಮಃ ಧೂಮ್ರಕೇತವೇ ನಮಃ ಗಣಾಧ್ಯಕ್ಷಾಯ ನಮಃ ಚಂದ್ರಾಯ ನಮಃ ಕುಮಾರಗುರುವೇ ನಮಃ ಮೋಷಕವಾಹನಾಯ ನಮಃ ಸರ್ವಸಿದ್ಧಿಪ್ರದಾಯಕಾಯ ನಮಃ ಮಹಾಗಣಪತಯೇ ನಮಃ। ನಾನಾವಿಧ ಪರಿಮಳಪತ್ರ ಪುಷ್ಪಾಣಿ ಸಮರ್ಪಯಾಮಿ ಮಹಾಗಣಪತಯೇ ನಮಃ। ದಿವ್ಯ ಧೂಪಂ ವಾದ್ಯಂ ಹೂ ಕೈಯಲ್ಲಿ ತಗೊಳ್ಳಿ, ಹೂ ಕೈಯಲ್ಲಿ ತಗೊಳ್ಳಿ।